ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांतिः। नमस्कारः। अहं स्क्रीन् शेर् करोमि। यः अस्माभिः यद्यत् पठितम् एकवारं पुनस्मरणं कुर्मः। पदं नाम अर्थवान् वर्णसमूहः, वाक्यं नाम एकपदीकरणम् एव समासः। समासः इति पदस्य अर्थः अस्ति संक्षेपः। अत्र स्मर्तव्यं संक्षेपः कस्य भवति, अर्थस्य संक्षेपः, न तु शब्दानां संक्षेपः इति। इदानीं समस्तपदस्य विवरणार्थं यद् वाक्यं लिख्यते तस्य वाक्यस्य नाम भवति विग्रहवाक्यम् इति। इदानीं समासानां प्रभेदान् पश्यामः। तत्र विग्रहवाक्यम् आश्रित्य समासः द्विविधः। यत्र लौकिकविग्रहवाक्यं पुनश्च प्रायः अयं समासस्य प्रभेदः नास्ति, विग्रहवाक्यस्य प्रभेदः अस्ति। लौकिकविग्रहवाक्यम् अलौकिकविग्रहवाक्यं। लौकिकविग्रहवाक्यस्य प्रयोजनम् अस्ति यत् लौकिकाः जनाः अवगच्छन्तु इति। अलौकिकविग्रहवाक्यस्य प्रयोजनम् अस्ति यत् अलौकिकाः अस्य प्रयोगं कुर्वन्तु। पुनश्च पदस्य व्युत्पादनार्थम् अलौकिकविग्रहवाक्यस्य प्रयोगं कुर्वन्ति वैयाकरणाः। तदनन्तरं प्रत्ययस्य समासकरणसमये बहूनां पदानां प्रत्ययस्य क्वचित् लोपः भवति, क्वचित् लोपः न भवति। एतदाश्रित्य पुनः समासः द्विविधः, लुक् समासः अलुक् समासः इति। लुक् समासः यत्र प्रत्ययानां लोपः भवति सः लुक् समासः, यत्र क्वचित् प्रत्ययानां लोपः न भवति अलुक् समासः। लोपः नाम अदर्शनम्। तस्य उदाहरणानि अपि अस्माभिः ह्यः दर्शितानि। तदनन्तरं तत्र समस्तपदे बहूनि पदानि भवन्ति। तत्र विद्यमानानां पदानां प्राधान्यताम् आश्रित्य पुनः समासः चतुर्विधः इति उच्यते। तत्र ते चत्वारः समासप्रकाराः सन्ति: अव्ययीभावः, तत्पुरुषः, द्वन्द्वः, बहुव्रीहिः इति। पुनश्च तत्पुरुषे कर्मधारयः, द्विगुः इति अन्तर्प्रभेदः। उत्तरपद पूर्वपदप्राधान्यं पूर्वपदार्थप्राधान्यम् अस्ति चेत् अव्ययीभावसंज्ञा, उत्तरपदार्थप्राधान्यम् अस्ति चेत् तत्पुरुषसमासः, उभयपदार्थप्राधान्यम् अस्ति चेत् द्वन्द्वसमासः, अन्यपदार्थप्राधान्यम् अस्ति चेत् बहुव्रीहिः इति प्रायः सामान्यतया एषः नियमः प्रवर्तते एव। तदनन्तरम् अस्माभिः यत्र केचन समासाः सन्ति ये एतेषु चतुर्षु अपि प्रकारेषु न अन्तर्भवन्ति, तादृशानां समासानां नाम भवति केवलसमासाः इति। पुनश्च समासः सर्वदा नित्यः इति नास्ति। अस्माभिः पठितं पूर्वं श्लोकेषु सर्वदा संधिः नित्यः इत्युक्ते संधिः कर्तव्यः एव, किन्तु वाक्येषु संधिः अनित्यः। इदानीं वाक्यरचनायां संधिः कर्तव्यः एव इति तत्र बद्धता नास्ति, किन्तु छन्दसः अनुकरणं यत्र क्रियते, यथा श्लोकेषु, स्तोत्रेषु,
मन्त्रेषु तत्र तु सन्धिः अनिवार्यः अस्ति। एवमेव समासः अपि केचन समासाः नित्यसमासाः इत्युक्ते समस्तपदस्य प्रयोगः एव कर्तव्यः, विग्रहवाक्यस्य प्रयोगः निषिद्धः अस्ति। किन्तु केचन समासाः अनित्यसमासाः इत्युक्ते क्वचित् विग्रहवाक्यरूपेण अपि तत्र तस्य प्रयोगः युज्यते अथवा समस्तपदरूपेण अपि तस्य प्रयोगः युज्यते इति तत्र द्वैविध्यम्। पुनः नित्यसमासस्य विग्रहवाक्यं न भवति, किन्तु भवति चेदपि तत्र अस्वपदविग्रहः इति उच्यते। इत्युक्ते समस्तपदे विद्यमानानि पदानि एव उपयुज्य विग्रहवाक्यं न रच्यते, अन्यानि पदानि उपयुज्य अपि विग्रहवाक्यं रच्यते इति अस्वपदविग्रहः इति। केवलं प्रथमे पाठे तावत् अत्र ग्रन्थे अयं द्वितीयः पाठः, समासस्य विषये अयं प्रथमः पाठः। केवलम् अस्माभिः तत्र समासः नाम कः, समासस्य बहुविधप्रभेदाः के, पुनश्च भिन्नरीत्या तत्र समासानां विभजनं कृतं वर्तते। क्वचित् विग्रहवाक्यमाश्रित्य, पदार्थप्राधान्यताम् आश्रित्य, नित्यत्वम् आश्रित्य, पुनश्च एतावदेव। अद्य वयं द्वितीयं पाठं प्रति गच्छामः। तत्पूर्वं प्रथमपाठे यदि संशयाः सन्ति चेत् तस्य समाधानं सम्प्राप्य अग्रे गच्छामः। अस्तु, तर्हि नास्ति इति अहं मन्ये। एकवारं पश्यामि के के आगताः इति, तदनुसारं कुत्र दृश्यते। केवलसमासस्य उदाहरणम् अस्ति वा? केवलसमासस्य उदाहरणम् अस्माभिः ह्यः दृष्टं वा? केवलसमासस्य उदाहरणम्। अस्तु, तर्हि सूत्रपाठः। केवलसमासस्य उदाहरणानि सन्ति, सम्प्रति न स्मरामि, किन्तु अन्वेषणं कृत्वा दृष्ट्वा एव अग्रे गच्छामः। चिन्ता केवलसमासः नो चेत् अन्यस्मिन् कक्षायां वा इदानीमेव पश्यामः। केवलसमासः इति अस्माभिः ज्ञातव्यमेव। अत्र भवान् तत्र भवान् इति प्रयोगः तदा तदा दृश्यते। अत्र भवान् तत्र भवान् इति केवलसमासस्य एकम् उदाहरणम् अत्रापि पश्यामः। इदानीं तत्र रघुवंशस्य मङ्गलश्लोकः अस्ति। वागर्थाविव संपृक्तौ वागर्थः पतये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तर्हि तत्र वागर्थौ इव, वागर्थाविव, वागर्थौ इति तत्र समस्तं पदमस्ति। तद् केवलसमासः इति उच्यते। किमर्थं केवलसमासः इत्युक्ते न अन्यस्मिन् कस्मिंश्चित् अपि तत्पुरुषे वा, अव्ययीभावे वा, बहुव्रीहौ वा, पुनश्च द्वन्द्वे वा, तेषु कुत्रचित् अपि ईदृशः समासः न अन्तर्भवति, किन्तु अयं कश्चन समासः, अतः केवलसमासः इति। अन्यानि अपि उदाहरणानि सन्ति, यथा भूतपूर्वः, पूर्वं भूतः, भूतपूर्वा घटना एषा,
भूतपूर्वा घटना एषा नाम एषा घटना पूर्वमेव अभवत् इति। तर्हि भूतपूर्व पूर्वं भूतः अयमपि केवलसमासस्य एव उदाहरणम् अस्ति। समासकरणं समासस्य करणार्थं सूत्रं भवेदेव। सूत्रं विना समासकरणं न शक्यते। एतादृशस्य भूतपूर्वः इति पदस्य समासकरणे नास्ति किमपि सूत्रम्, अतः केवलसमासः। तर्हि केवलसमासार्थं किं सूत्रम् अस्ति? सः सुपा इदमेव सूत्रम् अस्ति केवलसमासस्य कृते। उत्तरं प्राप्तं वा? आम्। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। रूपा भगिनी भवती पठति वा? तृतीयपाठः खलु? अव्ययम् अव्ययीभावश्च। भाषायां शब्दस्तावत् द्विविधाः। शब्दास्तावत् द्विविधाः। अनव्ययमव्ययं चेति। प्रायोन्यव्यपशब्दाः लिङ्गं विभक्तिं वचनं चानुसृत्य भिन्नरूपाः भवन्ति। तद्यथा पुंलिङ्गे तटः, स्त्रीलिङ्गे तटी, नपुंसकलिङ्गे तटम्। सम्पूर्णं पठनीयम् इति नास्ति। तत्र सारांशः कः इत्युक्ते, इदानीम् अस्माभिः ज्ञातं यत् पदं द्विविधम् इति अस्माभिः पठितं। तत्र पदं द्विविधम् इत्युक्ते तत्र किं किं? सुबन्तं तिङन्तम् इति पदं द्विविधम्। इदानीं भिन्नरीत्या पदम् अथवा शब्दस्य विभजनं क्रियते। अत्र शब्दः इति प्रयुक्तम्, अतः अहमपि शब्दः इत्येव लिखामि। तर्हि शब्दाः द्विविधाः इति अत्र अव्ययशब्दाः पुनश्च अनव्ययशब्दाः इति भिन्नरीत्या विभजनम्। अनव्ययशब्दाः नाम ये अव्ययशब्दाः न सन्ति ते अनव्ययशब्दाः। सरलमेव अस्ति। अनव्ययशब्दाः कथं भिन्नभिन्नरूपाणि प्राप्नुवन्ति? तर्हि तत्र लिङ्गं विभक्तिः वचनम् इति त्रीन् अंशान् अधिकृत्य अनव्ययशब्दाः भिन्नभिन्नरूपाणि प्राप्नुवन्ति। तदेव अत्र कोष्टके रूपाणि दत्तानि सन्ति। इदानीम् अग्रे गच्छामः। इदानीम् अव्ययशब्दानां विषये अत्र विवरणं दत्तमस्ति। रूपा भगिनी। किन्तु केचन शब्दाः लिङ्गादिकमनुसृत्य भिन्नरूपाः न भवन्ति। ते एव अव्ययानि इत्युच्यन्ते। अव्ययस्य लक्षणमित्थम् उक्तमस्ति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम् इति। पर्याप्तम्। अत्र लक्षणम् इति एकं पदम् अस्ति। अस्य पदस्य कः अर्थः? लक्षणम्। गुणः इति वा? अव्ययस्य लक्षणम् इत्थम् उक्तम् अस्ति। अव्ययं किं भवति इति अस्मिन् श्लोके उक्तम् अस्ति। अव्ययस्य लक्षणम् अस्मिन् श्लोके उक्तम् अस्ति। तर्हि लक्षणम् इति पदस्य कः अर्थः? आङ्ग्लभाषया वा कन्नडभाषया वा? ಗುಣಗಳು ಅಂತ ಹೇಳ್ಬೋದು. ಅವ್ಯಯದ ಗುಣ.
ಗುಣಗಳು. In English we will say characteristics. I don't know spelling correctly. Characteristics, or in one sense definition, लक्षणं. संस्कृत भाषायां न्यायशास्त्रे अस्य पदस्य प्रयोगः. प्रतिपदार्थं किं लक्षणम्, अव्ययं किं लक्षणम्, अव्ययस्य लक्षणम् अत्र अस्ति. सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यत् न व्येति तदपि. अत्र द्विवारं नकारः आगतः वा? यत् न व्येति, तर्हि एकः नकारः निवारणीयः अथवा डबल नेगेटिव पॉजिटिव भवति. यन्न व्येति तदव्ययम्. अस्य कः अर्थः इत्युक्ते इदानीम् अस्माभिः एकम् अव्ययम् उच्यते, तर्हि अपि इति एकम् अव्ययम् अस्ति इति चिन्तयन्तु. तर्हि अपि अव्ययम् अस्ति चेत् अस्यापि शब्दरूपाणि भवन्ति एव. प्रथमा, द्वितीया, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी प्रायः संबोधनं न भवति. एकवचनं, द्विवचनं, बहुवचनं. किन्तु वैशिष्ट्यं किं? सर्वत्र अपि इत्येव रूपं. डिट्टो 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 एतावत् पर्यन्तं डिट्टो. अतः त्रिषु लिङ्गेषु अस्यापि लिङ्गत्रये रूपाणि भवन्ति. सर्वासु विभक्तिषु अपि अस्य रूपाणि भवन्ति, किन्तु समानं रूपम्. अतः उच्यते अव्ययशब्दाः अपि सुबन्तानि एव इति. किन्तु विशिष्टसुबन्तानि येषां सर्वासु विभक्तिषु सर्वेषु वचनेषु रूपपरिवर्तनं न भवति. अतः अव्ययशब्दाः अपि सुबन्तानि एव, अव्ययशब्दाः अपि सुबन्तेषु एव अन्तर्भवन्ति इति अस्माभिः स्मर्तव्यम्. अस्तु, अग्रे भगिनि. उदाहरणं तत् पठामि वा? अत्र भाषायाम् इतः भाषायां कानिचन अव्ययानि सिद्धानि, अन्यानि कानिचन साध्यानि भवन्ति. उदाहरणार्थं सिद्धानि अव्ययानि उच्चैः, नीचैः, युगपत्, पृथक् इत्यादीनि साध्यानि अव्ययानि. कृत्वा, सत्कृत्य, आगन्तुम् इत्यादीनि. तथा, तदा, कुत्र, कथं, यतः इत्यादीनि. उपकृष्णम्, अधिहरि इत्यादीनि च. अत्र सिद्धानि अव्ययानि नाम वतः सिद्धानि, जन्मतः सिद्धानि, उच्चैः. किमपि कामपि प्रक्रियाम् अनुसृत्य अत्र अव्यय अवस्था न प्राप्ता. जन्मतः एव एतानि अव्ययानि. जन्मतः नाम किम् इति यदि वयं द्वितीयं प्रकारं पश्यामः तदा अस्माकं स्पष्टता भवति. कृत्वा, अत्र पूर्वमासीत् कृ इति धातुः. धातुः अव्ययं नास्ति, किन्तु त्वा प्रत्ययस्य योजनेन यद् रूपम् अभवत्, यद् रूपं साधितम् अभवत्, एतद् अव्ययम् अभवत्. साध्यानि, यानि रूपाणि साधनीयानि, those forms which have to be obtained, which have to be attained. Siddhani, already attained. Sadhyani, to be attained, to be formed. स्वतः जन्मतः एव उच्चैः, नीचैः, युगपत्, पृथक्. अत्र प्रकृति प्रत्यय विभजनं नास्ति. किन्तु एतेषु, तर्हि अत्र प्रथमायां पङ्क्तौ कृत्वा, सत्कृत्या, आगन्तुम्, अत्र सर्वत्र कश्चन धातुः अस्ति, पुनश्च तदनन्तरं कश्चन प्रत्ययः अस्ति. अत्र तथा, तदा, कुत्र, कथं, यतः कश्चन शब्दः अस्ति, तदनन्तरं कश्चन प्रत्ययः अस्ति. अत्र उपकृष्णम्, अधिहरि इत्यादीनि अत्र समासः भवति. समासवशात् अव्ययत्वम्.
एवम् अत्र साध्यानि नाम पूर्वं तावत् एतानि अव्ययानि न आसन्, किन्तु प्रत्ययमाश्रित्य वा समासमाश्रित्य वा एतानि अव्ययानि अनन्तरम् अभवन्। अत्र द्विविधम् अव्ययमपि द्विविधं, सिद्धम् अव्ययं, साध्यम् अव्ययं। बहुवचने सिद्धानि अव्ययानि, साध्यानि अव्ययानि। अत्र प्रश्नः अस्ति वा? अस्तु, अग्रे गच्छामः। इदानीम् एकं लघुवाक्यं लिखामि, अस्य अर्थं भवन्तः वदन्तु। मम वस्त्रं शुद्धीकरोतु इत्यस्य कः अर्थः? वस्त्रं क्षालयतु इति। इत्युक्ते अधुना वस्त्रं मलिनम् अस्ति, शुद्धं नास्ति, तत्र तस्य प्रक्षालनं कृत्वा वस्त्रं शुद्धं भवेत्। पूर्वं शुद्धं नासीत्, अनन्तरं शुद्धं भवेत्। तादृश स्थलेषु शुद्धीकरोतु, निर्मलीकरोतु एतादृशः प्रयोगः श्रूयते। अत्रापि कश्चन प्रत्ययः अस्ति, किन्तु प्रकृतं सः अस्माकं विचारणीयः विषयः नास्ति, किन्तु शुद्धीकरोतु। एवमेव अव्ययीकरोतु, अव्ययी भावः, पूर्वम् अनव्ययम् अनन्तरम् अव्ययं भवति, अव्ययी भावं प्राप्नोति, तस्य एव नाम अव्ययी भाव समासः इति। भगिनी इदानीं पठतु, तत् सम्यक् अवगम्यते। अव्ययी भावं समासः। अनव्ययम् अव्ययं भवति अत्यव्ययी भावः। भवति इति अव्ययी भावः। पुनः एकवारम्, अत्र एतत् मुख्यं वाक्यम् अस्ति अस्माकम्। अनव्ययम् अव्ययं भवति इति अव्ययी भावः। समासात् पूर्वम् अनव्ययं, समासात् नन्तरं भवति अव्ययम् इति सार्थकं नाम समासस्य इति। तर्हि पूर्वम् अव्ययं नासीत्, किन्तु अनन्तरम् अव्ययं भवति इत्येव अव्ययी भाव समासः इत्यस्य अर्थः, इत्यस्य समासस्य अर्थः। तर्हि अत्र प्रथमं सूत्रम् अस्ति अव्ययम्। एतत् पठतु भगिनी। विभक्त्यर्थादिषु वर्तमानम् अव्ययं सुबन्तेन नित्यं समस्यते, सः अव्ययी भावः। इदानीम् अत्र केचन अंशाः सन्ति। प्रथमः अंशः, किञ्चन अव्ययम् अस्ति। इदानीम् एकम् उदाहरणं स्वीकरोमि। ग्रन्थे यत् उदाहरणम् अस्ति तदेव उदाहरणं स्वीकरोमि। उप इति किञ्चन अव्ययम् अस्ति, वर्तमानम् अव्ययं वर्तते, अव्ययम् अस्ति। एतत् अव्ययं कस्मिन् अर्थे अस्ति? अस्य अव्ययस्य कः अर्थः? तत्र अव्ययस्य बहवः अर्थाः भवन्ति। विभक्त्यर्थादिषु इत्युक्ते अव्ययस्य के अर्थाः भवितुम् अर्हन्ति इति पश्यामः। प्रथमः अर्थः तावत् अस्ति विभक्त्यर्थः। विभक्त्यर्थः इत्यस्य कः अर्थः? इदानीं तृतीया विभक्तेः कः अर्थः? अस्माभिः कारकपाठे पठितं। तृतीया विभक्तेः कः अर्थः? करणं। सप्तमी विभक्तेः कः अर्थः? अधिकरणं। साधु, अधिकरणम्।
तर्हि विभक्त्यर्थः नाम कदाचित् एतद् अव्ययं करणार्थे भवेत्, अधिकरणार्थे भवेत् इत्युक्ते उप इति अव्ययस्य अर्थः कश्चन विभक्त्यर्थः एव भवितुं शक्नोति. Whatever the particular vibhakti stands for, the avyayam can take one of those meanings. This is one main option, vibhakti artha. But another thing is written adishu. Apart from this, there are anye arthaha. It can take some other meanings also, whichever has been listed in Vyakarana Shastra. For example, what is the meaning of upa? The meaning of upa is not vibhakti arthaha, but kaschana anyah arthaha, and the meaning of upa is samipam. Tarhi atra vibhakti arte asti va anyasmin arte asti va? अन्यस्मिन् अर्थे अस्ति. यतोहि समीपम् इति न कस्याश्चित् अपि विभक्तेः अर्थः भवितुम् अर्हति. करणं, कर्म, करणं, संप्रदानम्, अपादानम्, अधिकरणं, संबन्धे षष्ठी. अतः समीपम् इति विभक्त्यर्थः नास्ति. तर्हि कश्चन अन्यः एव अर्थः. अस्तु, समीपम्. तर्हि विभक्त्या अर्थादिषु वर्तमानम् अव्ययम् अस्ति. इदानीं समासकरणार्थं कनिष्ठपक्षे मिनिमम् पदद्वयम् आवश्यकम्. त्रयम् अस्ति चेदपि चिन्ता नास्ति. मिनिमम् कनिष्ठपक्षे न्यूनातिन्यूनं पदद्वयम् आवश्यकम्. तस्य एकपदीकरणं भवति. तर्हि एकं पदम् अत्र अव्ययम् अस्ति चेत् अपरं पदं किं भवेत्? सुबन्तं भवेत्. तर्हि एकम् अव्ययम् अस्ति चेत् तत् अपरं पदं सुबन्तं भवेत् इति अत्र वृत्तिः वदति. सुबन्तेन साकं समस्यते. समस्यते नाम युज्यते, समासवृत्तिं प्राप्नोति. तादृश समासस्य नाम अस्ति अव्ययी भावः. पुनः अयं कीदृशः समासः? नित्यसमासः. इत्युक्ते विकल्पेन अस्य विग्रहवाक्यस्य प्रयोगः न कर्तव्यः. नित्यसमासः अयं. नित्यं समस्यते, अतः अयं नित्यसमासः अस्ति. इदानीं पश्यामः उदाहरणानि. तर्हि सविता भगिनी भवती पठति वा? आं महोदय. उदाहरणे विभक्त्यर्थे. तर्हि अत्र आदौ विभक्त्यर्थे उदाहरणं लिखितम् अस्ति, तदनन्तरम् अन्ये अर्थे. अस्माभिः ज्ञातं किल, विभक्त्यर्थे केचन भवन्ति, अन्ये अर्थे अत्र उदाहरणद्वयं दत्तं, विभक्त्यर्थे अत्र एकमेव उदाहरणं दत्तं. अत्र सप्तमी विभक्त्यर्थे उदाहरणं दत्तम्. आम्. अधिहरि हरौ इति आध्यात्मि आत्मनि इति. तर्हि अधि इति अव्ययम् अस्ति. अस्य अव्ययस्य अर्थः कः? अस्य अव्ययस्य अर्थः अस्ति सप्तम्यर्थः. सप्तम्यर्थः नाम अधिकरणम्. अधिहरि इति पदं वयं प्रयुञ्ज्महे चेत् अर्थः अस्ति हरौ. हरिः नाम विष्णुः. तस्य सप्तमी विभक्ति रूपं हरौ, अधिहरि. अध्यात्मम्, आत्मनि इति. आत्मनि इति आत्मन् शब्दस्य सप्तमी विभक्ति रूपं. वाक्ये अस्य प्रयोगः कथम्? अध्यात्मम्. उदाहरणम्, एषः विषयः, एषः लेखः अध्यात्मं बोधयति. एषा कथा अधिहरि इत्युक्ते हरिविषये एषा कथा प्रवर्तते.
एषः लेखः अध्यात्मम् इत्युक्ते कथा आत्मनः विषये वर्तते इति अर्थः। अत्र अधि इति अव्ययं सप्तम्यर्थः अधिकरणम्। स्पष्टं वा महोदय? अध्यात्मम् इत्युक्ते सन्धि भवति खलु? सर्वदा समासेषु सन्धि भवति एव। अधि तर्हि अत्र अधि प्लस् आत्मम् अत्र सन्धिः कर्तव्यः एव, अतः अध्यात्मम् इति भवति। अधि इति सप्तमी कः प्रश्नः? अधि ಅಂದ್ರೆ ಸಪ್ತಮಿ ವಿಭಕ್ತಿ ಆಗತ್ತೆ ಅಥವಾ ಅಧಿಕರಣಾಂತ ಸಪ್ತಮಿ ವಿಭಕ್ತಿ ಆಗತ್ತೆ ಅಂತ ನಾನು ಹೇಗೆ ಅದು ತಿಳ್ಕೋಬೇಕು? ಸಮಾನಂ. ಸಪ್ತಮಿ ವಿಭಕ್तेः कः अर्थः? अधिकरणम् इत्येव. You can either say अधिकरणम् or you can say ಸಪ್ತಮ್ಯರ್ಥः or you can say ಸಪ್ತಮಿ ವಿಭಕ್ತ್ಯರ್ಥः. ಎರಡು ಒಂದೇ. ಇವಾಗ ಹೇಳ್ತೀವಲ್ವಾ 4 is equal to 2 plus 2. ರೈಟ್ ಹ್ಯಾಂಡ್ ಸೈಡ್ ಆದ್ರೂ ಹೇಳ್ಬೋದು, ಲೆಫ್ಟ್ ಹ್ಯಾಂಡ್ ಸೈಡ್ ಆದ್ರೂ ಹೇಳ್ಬೋದು. ಆತರ. ಬಟ್ ಬಾಕಿ ಇದೆಲ್ಲ ಮೀನ್ಸ್ ಪಂಚಮಿ ವಿಭಕ್ತಿ ಇದೆ, ಅದೆಲ್ಲ ಆಗುತ್ತಾ ಇಲ್ಲಿ? ಆಗುತ್ತೆ. ನಮ್ಗೆ ಇದು ಇನ್ನೆರಡು ಎಕ್ಸಾಂಪಲ್ ನೋಡ್ಬಿಡೋಣ. ನಮ್ಗೆ ಬರೀ 3 ಎಕ್ಸಾಂಪಲ್ ನಮ್ ಪಾಠ್ಯಕ್ರಮದಲ್ಲಿ ಕೊಟ್ಟಿದ್ದಾರೆ. ಬಟ್ ಮೂಲ ಸೂತ್ರದಲ್ಲಿ ಇನ್ನ ಸ್ವಲ್ಪ ಎಕ್ಸಾಂಪಲ್ಸ್ ಇದೆ. ಸೊ ಪಂಚಮಿದಲ್ಲೂ ಇದೆ, ಷಷ್ಠಿದಲ್ಲೂ ಇದೆ. ವಿಭಕ್ತ್ಯರ್ಥೆ ಅವ್ಯಯಾನಿ ಸಂತಿ. ಅನ್ಯಾಸಾಂ ವಿಭಕ್ತೀನಾಂ ಅರ್ಥೆ ಅಪಿ ಅವ್ಯयानि सन्ति। अत्र अस्माकं पाठ्यक्रमे केवलम् एकस्य उदाहरणं दत्तम् अस्ति। अस्तु, अग्रे गच्छामः। समीपार्थे उपकृष्णं कृष्णस्य समीपम्, उपवृक्षं वृक्षस्य समीपम्। तर्हि उप इति अव्ययस्य कः अर्थः? अत्र समीपम्, समीपम् इति अर्थः। पुनश्च अत्र सुबन्तं पदमस्ति कृष्णस्य वृक्षस्य इति सुबन्तं पदं, षष्ठी विभक्ति रूपम् अस्ति। इदानीम् उपकृष्णस्य पदद्वयस्य यदा समासः क्रियते तदा समस्तं पदं भवति उपकृष्णम्, उपवृक्षं, नित्यसमासः। उपकृष्णस्य ಅಂತ ಬರೆಯಕ್ಕಾಗಲ್ಲ ನಾವು. उपकृष्णं उपवृक्षं, बालकः गोपिकाः उपकृष्णं गच्छन्ति, बालकाः उपवृक्षं गच्छन्ति, धेनवः उपवृक्षं तिष्ठन्ति। किन्तु अनयोः द्वयोः विग्रहवाक्यं कीदृशम् अस्ति? स्वपद विग्रहवाक्यं वा अस्वपद विग्रहवाक्यं वा? स्वपद अस्ति। समीपम् इति पदं समस्ते पदे अस्ति वा? समीपं नास्ति। अतः अस्वपद विग्रहवाक्यम्, अस्वपद विग्रहवाक्यं, नित्यसमासः अस्वपद विग्रहवाक्यम्। अवगतं वा? आं महोदय, अवगतम्। इदानीं तृतीयम् उदाहरणम्। असम्प्रत्यर्थे अतिनिद्रं निद्रा सम्प्रति न युज्यते। सम्प्रति इति पदस्य कः अर्थः? इदानीं, नौ इति। असम्प्रति इति पदस्य कः अर्थः? अनन्तरं वा? नौ, अनन्तरं, नाट् नौ। इदानीं न, अनन्तरं कदाचित् वा भवतु, किन्तु इदानीं न। असम्प्रति, इदानीं न। असम्प्रति इत्यर्थे अति इति अव्ययस्य प्रयोगः अस्ति। तर्हि अति इत्यस्य कः अर्थः? अधिकम् इति नास्ति। अत्र अस्मिन् उदाहरणे अधिकम् इति नास्ति। अत्र अति इत्यस्य अर्थः अस्ति असम्प्रति, नाट् नौ। अतिनिद्रम्, नाट् नौ। किं नाट् नौ? निद्रा सम्प्रति न युज्यते।
इत्युक्ते अधुना निद्राकरणस्य कालः नास्ति। अधुना भवन्तः निद्रां कुर्वन्ति चेत् तत् समीचीनं न। सम्प्रति निद्रा न युक्ता, निद्रा न युज्यते। इट इज नॉट appropriate to sleep now. It is not appropriate or acceptable for you to sleep now. अयं कालः अतिनिद्रम्। कदाचित् कक्ष्यायाम् अध्यापकः उच्चैः वदति, तत्र केचन बालकाः निद्रां कुर्वन्ति पाठसमये, तदा अयं कालः अतिनिद्रम्, उत्तिष्ठन्तु, बहिः गत्वा मुखस्य प्रक्षालनं कृत्वा पुनरागत्य उपविशन्तु, सावधानं शृण्वन्तु, अतिनिद्रम् इति उच्चैः आक्रोशं करोति। इत्युक्ते अधुना निद्रायाः केवलम् अतिनिद्रम् इति वक्तव्यम्। अधुना निद्रा न कर्तव्या, अनन्तरं कदाचित् निद्रां कुर्वन्तु इत्यस्य दीर्घवाक्यस्य अपेक्षया अतिनिद्रम् इति लघुप्रयोगः। बहु निद्रां करोति इति न, बहु निद्रां करोति इति न, अतिनिद्रम्। अतिनिद्रं नाम तत्र किं, भवन्तः अनुचिते काले निद्रां कुर्वन्ति, बहुधा निद्रां कुर्वन्ति, किन्तु अधुना निद्रा न कर्तव्या। यदि कश्चन न्यायाधीशः न्यायालये निद्रां करोति चेत् अतिनिद्रम् इत्येव वक्तव्यम्। न कन्नड भाषायाम् अस्ति किल अति इति, वयम् अतिनिद्रे तुम्मा निद्रे मार्ताने, तथा नास्ति, तथा नास्ति। तत्र अति आधिक्ये अस्ति, अधिकं करोति इति आधिक्यार्थे, असम्प्रति अर्थे। अतिव्ययं करोति, धनस्य अतिव्ययं करोति। इदानीम् अतिभाषम् इति वदामि। अति इति अव्ययं खलु? अति इति अव्ययम्। अत्र सर्वदा प्रथमं पदम् अव्ययम् एव भवति, द्वितीयं पदं सुबन्तं भवति। अव्ययं प्लस् सुबन्तम्। अव्ययं सुबन्तेन सह नित्यं समस्यते। अत्र विशिष्टः अर्थः कुत्र तिष्ठति एतेषु पदेषु इत्युक्ते पूर्वभागे एव विशिष्टः अर्थः अत्र तिष्ठति। अतः प्रायः पूर्वपदार्थप्राधान्यम् एव अव्ययीभावसमासः। अति इत्यत्र विशिष्टः कश्चन अर्थः तिष्ठति। उप इत्युक्ते सामीप्यम्, अधि इत्युक्ते सप्तमी सप्तम्यर्थः। अति अत्र अस्मिन् उदाहरणे अति नाम असम्प्रति इति, न सम्प्रति असम्प्रति। इदानीम् अत्र मूलं सूत्रं दर्शयामि केवलम् अस्माकम् अवगमनार्थम्। अत्र केवलम् अव्ययम् इति लिखितं 216। मूलं सूत्रं किम् अस्ति तावत् 216 दृश्यते वा? मूलं सूत्रम् अत्र केवलम् अव्ययम् इति प्रथमं पदं सूत्रे। तदनन्तरम् अत्र यानि पदानि लिखितानि सन्ति, एतानि पदानि बहुविधान् अर्थान् सूचयन्ति। कस्मिन् कस्मिन् अर्थे अव्ययं भवितुं शक्यते। अत्र पश्यन्तु, विभक्तिः दृष्टम् अस्माभिः, सप्तमी विभक्तिः, समीपम्, उपकृष्णम्, असम्प्रति, असम्प्रति इति दृष्टं किल अस्माभिः, अतिनिद्रा, अतिनिद्रम्। किन्तु एतादृशाः अन्ये अर्थाः अपि सन्ति अव्ययानाम्। इदानीम् अधि विभक्तिः, समीपम् इति उप, समृद्धिः इत्यस्मिन् अर्थे सु इति अव्ययम्। वृद्धिः डिट्यूरियरेशन्, वृद्धिः न व्यु, वृद्धिः डिटीरियोरेशन्, दुस् दुर्, अर्थस्य अभावः निर्, अत्ययम् एक्स्पैरी डेट् अत्ययम्, अति ಅದಕ್ಕೂ ಅತಿ ಅಂತಾನೆ ಇದೆ. ಅಸಂಪ್ರತಿ ಅತಿ
शब्द प्रादुर्भावः appearance of the word तत् पश्चात् अनतಕ್ಕೆ ಆಮೇಲೆ ಅನತಕ್ಕೆ ಅನು ಎಲಿಜಿಬಿಲಿಟಿ ಯೋಗ್ಯತೆ ಯಥಾ ಆನುಪೂರ್ವ್ಯ ಅಂದ್ರೆ ಸೀಕ್ವೆನ್ಸ್ ಇದೇ ಆರ್ಡರ್ ಅಲ್ಲಿ ಬರಬೇಕು, ಇದಾದ್ಮೇಲೆ ಇದು, ಇದಾದ್ಮೇಲೆ ಇದು, ಇದಾದ್ಮೇಲೆ ಇದು. ಅನು ಯೌಗಪದ್ಯ ಒಂದೇ ಸಲಿ ಆಗ್ಬೇಕು. ಸಾದೃಶ್ಯ ಅದಕ್ಕೆ ಸ ಅಂತ ಅವ್ಯಯಂ. ಸಂಪತ್ತಿ ಅದಕ್ಕೆ ಸ ಅಂತ ಅವ್ಯಯಂ. ಸಾಕಲ್ಯಾರ್ಥ ಸಂಪೂರ್ಣವಾಗಿ ಅದಕ್ಕೆ ಸ ಅಂತ ಅವ್ಯಯಂ. ಅಂತವಚನಂ ಅಲ್ಲಿವರ್ಗು ಪರ್ಯಂತಂ ಅಂತ ಹೇಳ್ತೀವಲ್ವಾ, ಸ ಅಂತ ಅವ್ಯಯ. ಇಷ್ಟು ಅವ್ಯಯಗಳದು ಉದಾಹರಣೆ ಭಾಷ್ಯದಿಂದ ಕೊಟ್ಟಿದ್ದಾರೆ. ಇದಕ್ಕೆ ಕೆಲವೊಂದು ಪದಗಳು ಇದೆ. ಫಾರ್ ಎಕ್ಸಾಂಪಲ್ ಯೋಗ್ಯತಾಯಾಮ್ ಅನು ಅಂತ ನಾವು ಓದಿದೀವಿ ಮೇಲೆ. ಅನುರೂಪಂ ವರಸ್ಯ ಏಷಾ ವಧು ವರಸ್ಯ ಅನುರೂಪಂ ಅಸ್ತಿ. ರೂಪಯೋಗ್ಯಂ ಭವತಿ. ವಧು ವರಸ್ಯ ಅನುರೂಪಂ ಅಸ್ತಿ. ಅತಿ ಅತ್ಯಯ ಅಂದ್ರೆ ಆಗೋಗಿರೋದು. ಅತೀತಾನಿ ಹಿಮಾನಿ, ಹಿಮಾನಿ ಅಂದ್ರೆ ಸ್ನೋ. ಅತಿ ಹಿಮಂ. ಅತಿಹಿಮಂ ಪರ್ವತಃ ಏಷಃ ಅಂದ್ರೆ ಈಗ ಹಿಮಪಾತ ಇಲ್ಲ, ಇದಕ್ ಮುಂಚೆ ಹಿಮಪಾತ ಆಗಿತ್ತು, ಈಗ ಹಿಮಪಾತ ಕಾಲ ಆಗೋಯ್ತು, ಆ ರೀತಿ ಪರ್ವತ. ಅತಿಹಿಮಂ ಪರ್ವತಃ ಏಷಃ. ಹಿಮಾನಿ ಅತೀತಾನಿ. महोदय तत् अस्माकं स्वातन्त्र्यं किल. इदानीं अतिहिमम् इति वयं बहु हिमम् इति कर्तुं शक्नुमः, अतीतानि हिमानि इत्यपि कर्तुं शक्नुमः. तदा विवक्षाभेदः तदेव उच्यते, विवक्षाभेदः. कः प्रसङ्गः, प्रसङ्गमाश्रित्य अस्माभिः कः अर्थः इति निर्णेतव्यः. प्रसङ्गः न ज्ञायते चेत् तर्हि ಇಲ್ಲಿ ಉತ್ತರಾನು he has added a new feature. I just pressed this book, so he's showing ಅವಿಘ್ನಮಸ್ತು ಅವ್ಯಯಂ ವಿಭಕ್ತಿ ಸಲಕ್ಷ್ಮಣ. ಈ ಸೂತ್ರದ್ದು ರಘುವಂಶ ವ್ಯಾಖ್ಯಾನದಲ್ಲಿ ಉಲ್ಲೇಖ ಮಾಡಿದ್ದಾರೆ, ಈ ಒಂದು ಸರ್ಗದಲ್ಲಿ, ಈ ಒಂದು ಶ್ಲೋಕದಲ್ಲಿ ಅಂತ ಈಸ್ ಲಿಂಕಿಂಗ್. ಸಲಕ್ಷ್ಮಣ ಅತ್ರ ಇತ್ಯಾದಿವ ಅರ್ಥಾಭಾವ ಅವ್ಯಯೀ ಭಾವೆ ಅಂತ ಸಲಕ್ಷ್ಮಣ. ಇವಾಗ ಸಲಕ್ಷ್ಮಣ ಅಂತ ಇದೆ, ಇಲ್ಲಿ ಸ ಅನ್ನೋದು ಎಷ್ಟು ಅರ್ಥಗಳಿಗಿದೆ. ಸ ಸ ಸ ಯಾ ಅರ್ಥ ತಗೋಬೇಕು? ಲಕ್ಷ್ಮಣೇನ ಸಹಿತಃವ, ಲಕ್ಷ್ಮಣನ ಸದೃಶಃವ, ಲಕ್ಷ್ಮಣ ಜೊತೆ ಒಂದೇ ಸಮಯದಲ್ಲಿವ, ಲಕ್ಷ್ಮಣ ಸಂಪತ್ತಿ ಅಂತವ, ಯಾ ಅರ್ಥ ತಗೋಬೇಕು ಅಂದ್ರೆ ಅದಕ್ಕೆ ಸಂದರ್ಭ ಕಹ ಇತಿ ಜ್ಞಾತ್ವಾ ಏವ ಅರ್ಥಸ್ಯ ನಿರ್ಣಯ. किन्तु अस्माकं पाठ्यक्रमे एते सर्वे अर्थाः न सन्ति, सरलीकृतं वर्तते. अस्माकं कृते उदाहरणत्रयमेव. विभक्त्यर्थे केवलं सप्तमी विभक्तिः, अन्येषु अर्थेषु समीपार्थे उप असम्प्रत्यर्थे अति. येषाम् अधिका जिज्ञासा अस्ति ते साक्षात् अष्टाध्यायी वेब्सैट् मध्ये सूत्रम् अन्विष्य तत्र ते पठितुं शक्नुवन्ति. अस्तु, इदानीं स्पष्टं किल सर्वेषां? विभक्त्यर्थे कानिचन अव्ययानि, अन्येषु अर्थेषु कानिचन अव्ययानि. कदाचित् समानस्य अव्ययस्य यथा स इति बहवः अर्थाः भवन्ति. तेषु सन्दर्भेषु तत्र कः प्रसङ्गः, पूर्वं वाक्यं किम्, अग्रिमं वाक्यं किम् इत्थं दृष्ट्वा एव अस्य निर्णयः शक्यः. अस्तु, इदानीम् अग्रे दीपा भगिनी आगतवती वा? सा नास्ति. अस्तु, तर्हि रूपा भगिनी भवती एव पठतु. सूत्रं यथा सादृश्ये. अत्र विभजनं कृत्वा एव पठतु भगिनी. केवलम् अत्र सूत्रे
यथा असादृश्ये वृत्तिः यथा इति एतदव्ययम् असादृश्ये वर्तमानं सुबन्तेन सह समस्यते अव्ययीभावश्च समासो भवति। वृत्तिमेकवारं स्पष्टीकरोमि। यथा यथा इत्येव अव्ययम् अस्ति। अस्माकम् अव्ययम् इत्यत्र यथा। एतद् अव्ययं कस्मिन् अर्थे वर्तते? असादृश्ये अर्थे वर्तते। अस्माकं सुपरिचितम् अस्ति सादृश्ये अर्थे। यथा राजा तथा प्रजाः। सादृश्ये यथा राजा भवति सदृशाः प्रजाः भवन्ति। सादृश्यं नाम सिमिलर्। यथा इत्यस्य प्रयोगं वयं बहुधा सादृश्ये अर्थे कुर्मः। तत् सहजम् अस्माकं प्रायः अन्यासु भाषासु अपि। किन्तु अत्र यथा असादृश्ये अर्थे इत्यस्य विवरणम् एतत् सूत्रं करोति। असादृश्ये तर्हि इति एतद् अव्ययं। किम् अव्ययं? यथा इति अव्ययम् असादृश्ये अर्थे वर्तते चेत् तदा सुबन्तेन सह। तर्हि अहम् उक्तवान् पूर्वमेव पदद्वयम् आवश्यकम् एकपदीकरणार्थं। प्रथमं तावत् अव्ययं, द्वितीयं सुबन्तम्। अव्ययम् अत्र यथा इति निश्चितम् अस्मिन् सूत्रे। सुबन्तेन सह समस्यते, समासं प्राप्नोति। अस्य समासस्य नाम अपि अव्ययीभावः समासः इति। अव्ययीभावः समासः। अत्र केवलं पदं पठामः। विग्रहवाक्यं दुष्टम् अस्ति अस्मिन् ग्रन्थे। अतः विग्रहवाक्यं वयम् अष्टाध्यायी वेब्सैट् मध्ये पश्यामः। केवलं पदद्वयं पठतु भगिनि। यथा वृद्धं, यथा अध्यापकम्। इदानीम् अस्य अर्थः किमर्थं दुष्टः इति भवन्तः एव अचिरात् ज्ञास्यन्ति। 217 यथा असादृश्ये। यथा असादृश्ये इति सूत्रम्। इदानीम् एतद् वाक्यं भवती पठतु रूपा भगिनी। सादृश्यम् इति एतद् वाक्यम्। सादृश्यम् इति अर्थं विहाय अन्येषु अर्थेषु प्रयुक्तः यथा इति शब्दः समर्थेन सुबन्तेन सह समस्यते। अयं समासः अव्ययीभावः नाम्ना ज्ञायते। स्पष्टम्। इदानीम् उदाहरणं पश्यामः। ब्लू कलर भागं यदहं हाइलाइट कृतवान् तद्भागं पठतु भगिनि। सादृश्य इति किं? यथा देवदत्तस्तथा यज्ञदत्तः। पूर्वं भगिनि। तर्हि सम्पूर्णं पठतु। काशिकायाः सम्पूर्णं भागं पठतु। यथा इत्येतदव्ययम् असादृश्ये वर्तमानं सुपासः समस्यते अव्ययीभावश्च समासो भवति। इदानीं किं ज्ञायते इत्युक्ते काशिकायां यद् प्रथमं वाक्यं भवति तदेव अस्माकं ग्रन्थे वृत्तिः इति लिखितमस्ति। सर्वत्र अहं दृष्टवान्। काशिका इति अष्टाध्याय्याः व्याख्यानग्रन्थः। अत्र प्रथमं यद् वाक्यं लिखितं तदेव अस्माकं पाठ्यक्रमे वृत्तिः इति लिखित्वा तदेव वाक्यं लिखितमस्ति। कॉपी पेस्ट। सुबन्तेन इति अत्र लिखितम्। अत्र सुप सुबन्तम् उभयमपि समानमेव। सुप अत्र सुबन्तेन इति। इदानीम् अग्रे पश्यामः। यथा वृद्धं ब्राह्मणानाम् एवं विभजनं करोतु। द्वितीया विभक्तिः बहुवचनं। ब्राह्मण शब्दस्य द्वितीया विभक्तिः बहुवचनं। ब्राह्मणानां
नाम नाम षष्ठी विभक्तिः भवति। षष्ठी अभवत्। ब्राह्मणानं ब्राह्मणान् रामान् ब्राह्मणान् अमन्त्रस्व ब्राह्मणान् आमन्त्रयस्व अमन्त्रयस्व ब्राह्मणान् अमन्त्रयस्व। आमन्त्रयस्व। ओके ओके। यथा आमन्त्रणं नाम किम्? इन्वैटिङ्ग्। इन्वैटिङ्ग्। आमन्त्रयस्व इति आत्मनेपदी लोट् लकार मध्यमपुरुषः। मध्यम इत्युक्ते कश्चन ज्येष्ठः अन्यं वदति। यथा वृद्धं ब्राह्मणान् आमन्त्रयस्व। अस्य अर्थः कः? यथा वृद्धम् इति पदस्य कः अर्थः? पठतु भगिनि। ये वृद्धाः यथा वृद्धम्। इदानीं कुत्रचित् ब्राह्मणाः तिष्ठन्ति। यथा वृद्धं ब्राह्मणान् आमन्त्रयस्व। तेषु ब्राह्मणेषु केचन ज्येष्ठाः केचन कनिष्ठाः। यथा वृद्धं नाम ये वृद्धाः ब्राह्मणाः सन्ति तान् आमन्त्रयस्व। अन्यान् मा आमन्त्रयस्व। यथा वृद्धं नाम ये वृद्धाः। इदानीं यथा अध्यापकम् इत्यस्य कः अर्थः भवति? ये अध्यापकाः। किट्टी पार्टी इति पदं ज्ञातं किल? तत्र कदाचित् एषा क्रीडा भवति। यार्याರು ಪಿಂಕ್ ಪರ್ಸ್ ತಗೊಂಡು ಬಂದಿದ್ದಾರೆ ಕೈ ಎತ್ತಿ. ಯಾರ್ಯಾರು ಇವತ್ತು ನೀಲಿ ಸಾರಿ ಉಟ್ಕೊಂಡು ಬಂದಿದ್ದಾರೆ? ಲೆಫ್ಟ್ ಹ್ಯಾಂಡ್ ವಾಚ್ ಹಾಕೊಂಡು किं भगिनी? ब्लू सारी यार्याರು ಹಾಕೊಂಡಿದ್ದೀರಾ ಬನ್ನಿ ಅಂತ. तर्हि किं वक्तव्यं? यथा नीलधारी ये नीलवस्त्रधारिणः सन्ति ते आगच्छन्तु। यथा नीलधारी आगच्छन्तु। यथा कृष्णकेशम् उत्तिष्ठन्तु। ये कृष्णकेशाः सन्ति इत्युक्ते येषां केशाः कृष्णवर्णीयाः सन्ति ते उत्तिष्ठन्तु। श्वेतवर्णीयाः केशाः येषां सन्ति ते उपविशन्तु। तस्मिन् अर्थे यथा इति। यथा वृद्धं यथा अध्यापकम्। अवगतं किल? शब्दं किमपि वदति अर्थः किमपि अस्ति। शब्दं किमपि वदति अर्थः किमपि एव अस्ति। तथा नास्ति। अस्य शब्दस्य अयमेव अर्थः। सादृश्यार्थः परिचितः अस्माकम्। अतः वयं किं वदामः? एतद् असमीचीनम् अस्ति, भिन्नार्थः अस्ति, विपरीतार्थः अस्ति। अस्माकं परिचयः नास्ति भाषायाः। वयं भाषायां यदि भाषा समुद्रः अस्ति चेत् वयं तावत् जलकणान् पिबामः। भाषा समुद्रः। तत्र अवगाहनमपि न कृतम् अस्माभिः। किन्तु समयम् अन्नतु ಇನ್ನೊಂದು ಅವ್ಯಯೀಭಾವ ಸಮಾಸ। ಯಾ ಸಮಯಂ ಆಗಚ್ಚಂತು ತತ್ರ ಏತಾದೃಶಂ ವಿಗ್ರಹವಾಕ್ಯಂ ಯುಜ್ಯತೆ। ಸಮಯಂ ಅನತಿಕ್ರಮ್ಯ। ಯಥಾ ಶೀಘ್ರಂ ಯಥಾ ಸಮಯಂ ಯಥಾ ಉಕ್ತಂ ಯಥೋಕ್ತಂ ಉಕ್ತಂ ಅನತಿಕ್ರಮ್ಯ। महोदय इको भवदस्ति। कस्मात् भवति इति द्रष्टव्यम्। अवगतं वा? इदानीम् अग्रे गच्छामः। तर्हि अतः अत्र अहम् उक्तवान् दोषः अस्ति इति। वृद्धान् अनतिक्रम्य इति नास्ति। भगिनी अपि अस्मान् उक्तवती, लीलावती भगिनी अपि अत्र दोषः अस्ति। अपरस्मिन् पाठे भगिनी अपि
ये वृद्धाः ये अध्यापकाः इत्येव अस्मान् बोधितवती। तद्दिने भगिनी अपि उक्तवती अत्र टङ्कणदोषः अस्ति, अस्य अनुसरणं मा कुर्वन्तु। इदानीम् अग्रे गच्छामः। अस्तु सविता भगिनी। महोदय, सूत्रं सुप्रतीनां मात्रार्थे। विभज्य वदतु। सुप् सुप् सुप्रतीना सुप्रतीना नैव सुप् प्लस् प्रतिना, सुप् प्रतिना मात्रार्थे पदत्रयम् अस्ति। मात्रार्थे वृत्तिः मात्रार्थे वर्तमानेन प्रतिना सह सुबन्तं समस्यते, अव्ययीभावश्च समासो भवति। मात्रा बिन्दुः स्तोकमल्पमिति एकार्थः। इदानीं पश्यामः अत्र किम् अव्ययं पदं किम् अस्ति अस्मिन् सूत्रे? प्रति इति। अनेन अव्ययेन सह समासः भवति। अत्र तृतीया विभक्तिः प्रतिना सह। केवलं तस्य दर्शनार्थम् अव्ययस्य विभक्तिरूपाणि न भवन्ति, तथापि अनेन पदेन साकम्, अनेन अव्ययपदेन, अनेन प्रतिना सुबन्तं समस्यते इति केवलं वक्तुम् एतादृशः विशिष्टः प्रयोगः कृतः। तर्हि प्रति इति एकं पदम्, अव्ययं प्लस् सुबन्तम् इस् इक्वल् टु समस्तं पदम्। अत्र प्रति इति अव्ययं प्लस् किमपि सुबन्तम्। प्रति इत्यस्य कः अर्थः? अत्र कस्मिन् अर्थे प्रति? भिन्नार्थे वा? अत्र प्रथमं पदमस्ति। कस्मिन् अर्थे? मात्रार्थे। मात्रा इति पदस्य कः अर्थः? बिन्दुः, एकं बिन्दुः, स्तोकम्, अल्पं, किञ्चित्। एकार्थः, एकार्थः नाम समानः अर्थः इति। मात्रा बिन्दुः स्तोकम् अल्पं पदानि भिन्नानि, अर्थः एकः एव। किञ्चित् लेशः, मात्रा लेशः, बिन्दुः स्वल्पम् अल्पं किञ्चित् स्तोकं पर्यायपदानि। अस्मिन् अर्थे प्रति इति एकम् अव्ययम् अस्ति। एतदव्ययम् उचितेन सुबन्तेन, समर्थेन सुबन्तेन, अप्लिकबल सुबन्तेन सह समासं प्राप्नोति। इदानीम् उदाहरणद्वयं पठतु भगिनि। शाकप्रति शाकस्य लेशः, स्तूपप्रति स्तूपस्य लेशः। इदानीं बालकः बुभुक्षितः अस्ति। सः पाकशालां गत्वा मातरं पृच्छति, माता माता सूपः अस्ति वा? माता वदति सूपप्रति अस्ति। सूपप्रति अस्ति नाम सूपस्य लेशः एव अस्ति, अल्पभागः एव अस्ति सूपस्य, अल्पः एव सूपः अस्ति, अधिकं नास्ति। शाकानि क्रेतव्यानि वा? आम्, माता वदति आम्। अधुना पाकशालायां शाकप्रति अस्ति इत्युक्ते शाकस्य लेशः एव अस्ति। शाकः नाम वेजिटेबल्स्, फलं, शाकः, शाकम् उभयलिङ्गात्मकं पदं, पुल्लिङ्गम् अपि अस्ति, नपुंसकलिङ्गम् अपि अस्ति। किन्तु अस्माकं प्रति इति अव्ययस्य प्रयोगः कुत्र परिचितः? वृक्षं प्रति गच्छति, ग्रामं प्रति गच्छति, रामं प्रति वदति। तदेव अस्माकं परिचितः प्रयोगः। अत्र कश्चन नूतनः प्रयोगः, शाकप्रति, सूपप्रति। स्तोक इत्यस्य अर्थः शिशु इति वा? सूप न, स्तोकम् अल्पम् इति समानः अर्थः। स्तोकं नाम लिटिल, अल्पं लिटिल, बिंदु मात्रं स्वल्पाने, मात्रा स्वल्प, ಎಲ್ಲದಕ್ಕೂ ಒಂದೇ ಅರ್ಥ, ಸ್ವಲ್ಪ ಅರ್ಥ। लेशः तोकम् इत्युक्ते बालः इति अहं लिखितवती।
ममापि लिखितमस्ति अतः प्रायः भिन्नाः अपि अर्थाः भवेयुः। कोशे एकवारं पश्यामः। स्तोकः इति विशेषणं पदं, तत्र किं यदि विशेषणम् अस्ति चेत् त्रिषु लिङ्गेषु तदा अल्पः इति अर्थः। किन्तु स्तोकः इति पुल्लिङ्गमपि पदमस्ति, तत्र चातकः इति पक्षिविशेषः, बिन्दुः इत्यपि अस्ति, कणा इति किमपि अस्ति। किन्तु अत्र वयं कन्नडकोशे पश्यामः, तदा एव स्पष्टता भवति। ಇವಾಗ ವಿಶೇಷಣ ಅಂದ್ರೆ ಇಲ್ಲಿದೆ, ಅಲ್ಪವಾದ ಸ್ವಲ್ಪವಾದ ಸ್ತೋಕ ವಿಶೇಷಣ ಅಂತ ತಗೊಂಡ್ರೆ, ಅಂದ್ರೆ ಸಣ್ಣವಾದ ಚಿಕ್ಕದಾದ, ಸಣ್ಣದಾದ ಚಿಕ್ಕದಾದ, ಅಲ್ಪವಾಗಿ ಸ್ವಲ್ಪವಾಗಿ, ಇದು ವಿಶೇಷಣ ಸ್ತೋಕ ಅಂತ ತಗೊಂಡ್ರೆ. ವಿಶೇಷದ ಪುಲ್ಲಿಂಗ ರೂಪನೂ ಇದೆ, ಅಲ್ಲೂ ಕೂಡ ಅಲ್ಪ ಪ್ರಮಾಣ ಬಿಂದು ಹನಿ ತೊಟ್ಟು. ಇವಾಗ ಹನಿ ತೊಟ್ಟು, ಐ ಡೋಂಟ್ ನೋ ವಾಟ್ ಆರ್ ದೀಸ್ ಟು ಮೀ, ಏನಿದೆ ಮೀನಿಂಗು? ಡ್ರಾಪ್ ಅಂತಾನೆ, ಹನಿ ತೊಟ್ಟು. तर्हि समानः अर्थः एव, पुल्लिङ्गपदमपि अस्ति विशेषणं पदमपि अस्ति। चातक पक्षी अस्ति, स्तोक पुल्लिङ्गे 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 ಸ್ವಲ್ಪ ಇಲ್ಲಿ ಅಷ್ಟೇ ಕೊಟ್ಟಿದ್ದಾರೆ ನೋಡಿ, ಮಾತ್ರ, ಲೇಷ, ಕಣ, ಅಣು, ಅಲ್ಪ, ಇದೆಲ್ಲ ಅಂದ್ರೆ ಲಿಟಲ್ನೆಸ್ ನಲ್ಲಿ ಅದೇ ಒಂದು ಕ್ಯಾಟಗರಿಯಲ್ಲಿ ಅರ್ಥ ಬರುತ್ತೆ ಪ್ರತಿ ಅನ್ನೋದಕ್ಕೆ. ಈಗ ಒಂದು ಅಬ್ಸರ್ವ್ ಮಾಡಿ, ಇಲ್ಲಿ ಅವ್ಯಯ ಎಲ್ಲಿದೆ? ಉತ್ತರ ಪದಂವಾ ಪೂರ್ವ ಪದಂವಾ? ಉತ್ತರ ಪದ. ಉತ್ತರ ಪದ. ಉತ್ತರ ಪದ. ಅತಃ ಪ್ರಾಯಃ ಇತಿ ಉಕ್ತಂ ತತ್ರ ಉತ್ತರ ಪದಮಸ್ತಿ. ಪುನಃ ಪ್ರಾಯಃ ಅಂತ ಹೇಳ್ಕೊಂಡ್ಬಿಡ್ಬೇಕು ಮುಂಚೆ. ಹೌದು. ಇನ್ನೊಂದು ಅಬ್ಸರ್ವ್ ಮಾಡಿ, ಇಲ್ಲಿ ಸುಬಂತೇನ ಸಹ ಸಮಸ್ಯತೆ ಅಂತಿದೆ, ಇಲ್ಲಿ ಪ್ರತಿನಾ ಸಹ ಸಮಸ್ಯತೆ ಅಂತಿದೆ. ಯಾವ್ದು ರೈಟ್ ಸೈಡ್ ಇದೆಯೋ ಅದನ್ನ ತೃತೀಯ ವಿಭಕ್ತಿಯಲ್ಲಿ ಯೂಸ್ ಮಾಡಿ ವೃತ್ತಿಯಲ್ಲಿ ಬರೀತಾರೆ. ಇಲ್ಲಿ ಸುಬಂತ ರೈಟ್ ಸೈಡ್ ಇದೆ, ವೃದ್ಧಂ, ವೃದ್ಧ, ಅಧ್ಯಾಪಕ, ಅನೇನ ಸಹ ಸಮಸ್ಯತೆ. ಇಲ್ಲಿ ಪ್ರತಿನಾ ಸಹ ಅಂತಿದೆ, ಸೊ ಅದು ಪ್ರತಿ ರೈಟ್ ಸೈಡ್ ಬರುತ್ತೆ ಅಂತ ಅರ್ಥ ಆಯ್ತು ನಮ್ಗೆ. ಅದು ಇನ್ನೊಂದು ಕ್ಲೂ ನಮ್ಗೆ. ಅದಕ್ಕೋಸ್ಕರ ಸೂತ್ರದಲ್ಲಿನೂ ಅವ್ರು ಹಂಗೆ ಬರ್ದಿದ್ದಾರೆ, ಸುಪ್ ಪ್ರತಿನಾ, ಸುಪ್ ಫಸ್ಟ್ ಬರ್ದಿದ್ದಾರೆ, ಪ್ರತಿನಾ ಆಮೇಲೆ ಬರ್ದಿದ್ದಾರೆ. ಅದಕ್ಕೂ ಒಂದು ಕ್ಲೂ ನಮ್ಗೆ. ಅಸ್ತು, ಅಗ್ರೆ ಗಚ್ಚಾಮಃ. ಇದಾನಿಂ ದ್ವಯಮೇವ ಅವಶಿಷ್ಟಂ, ತದನಂತರಂ ಅಭ್ಯಾಸಃ, ಅತಃ ಅಧಿಕಃ ಕಾಲಃ ನ ಅಪೇಕ್ಷ್ಯತೆ. ಸವಿತಾ ಭಗಿನಿ. ಸೂತ್ರ ಪಾರೆ ಮಧ್ಯೆ ಷಷ್ಟ್ಯ ವಾ. ಇದು ನಾವು ಮನಸ್ಸಲ್ಲಿ ಇಟ್ಕೋಬೇಕು, ವಾ ಅನ್ನೋದು. ಆಮೇಲೆ ನೋಡೋಣ ಏನಕ್ಕೆ ಅಂತ. ಪಾರ ಮಧ್ಯ ಶಬ್ದವು ಷಷ್ಟ್ಯಂತೇನ ಸಹ ವಿಭಾಷಾ ಸಮಸ್ಯತೆ, ಅವಿಭಾವಶ್ಚ ಸಮಾಸೋ ಭವತಿ. ಏಕ ನಿಮಿಷ ಭಗಿನಿ. ಇವಾಗ ಇಲ್ಲಿವರೆಗೂ ಡ್ಯಾಶ್ ಸಹ ಸಮಸ್ಯತೆ ಅಂತ ಬರ್ತಾ ಇತ್ತು, ಸುಬಂತೇನ ಸಹ, ಸುಬಂತೇನ ಸಹ ಅಂತ, ಕರೆಕ್ಟಾ? ಇಲ್ಲಿವರೆಗೂ ಇಲ್ಲಿ ಸುಬಂತೇನ ನಿತ್ಯಂ, ಇಲ್ಲೂ ಸುಬಂತೇನ ಸಹ, ಇಲ್ಲೂ ಸುಬಂತಂ. ಬಟ್ ಇಲ್ಲೇನ್ ಬರ್ದಿದ್ದಾರೆ? ಇದೊಂದು ಸ್ಪೆಷಲ್ ಕ್ಯಾಟಗರಿ, ಷಷ್ಟ್ಯಂತೇನ ಸುಬಂತೇನ ಏವ. ಬೇರೆ ಯಾವುದು ಬರಲ್ಲ, ಇದೇನೇ ಬರ್ಬೇಕು ಅಂತ. ಬೇರೆ ವಿಭಕ್ತಿ ಎಂಡಿಂಗ್ ಸುಬಂತೇನ ಸಾಕಂ ನ ಭವತಿ, ಷಷ್ಟ್ಯಂತೇನ ಸುಬಂತೇನ ಏವ ಇತಿ ಅತ್ರ ವಿಶಿಷ್ಟತೆಯ ಉಕ್ತಂ ವರ್ತತೆ. ಪುನಶ್ಚ ಷಷ್ಟ್ಯಂತೇನ ಸಹ ಸಮಸ್ಯತೆ, ಈ ಎರಡು ಭಾಗ ಮಧ್ಯದಲ್ಲಿ ವಿಭಾಷಾ ಅಂತ ಒಂದು ನೂತನ ಪದ ಸೇರಿಸಿದ್ದಾರೆ. ಅದೇ ವಾಗೆ ಅರ್ಥ, ಅಂದ್ರೆ ಆಪ್ಷನಲಿ. ಇದು ನಿತ್ಯ ಸಮಾಸಹನ, ಅನಿತ್ಯ ಸಮಾಸಹನ? ವಿಭಾಷಾ ಇತ್ಯುಕ್ತೆ किं महोदय? ಆಪ್ಷನಲಿ. ಆಪ್ಷನಲಿ. ಆಪ್ಷನ್ ಅಂದ್ರೆ ಬೇಕಿದ್ರೆ ಮಾಡ್ಬೋದು, ಇಲ್ಲ ಅಂದ್ರೆ ಬೇಡ. ಅನಿತ್ಯ ಸಮಾಸಂ ಭವತಿ. ಇದು ಅನಿತ್ಯ ಸಮಾಸ. ಪಾರೆ ಮಧ್ಯೆ ಷಷ್ಟ್ಯಾವ ಅನಿತ್ಯ ಸಮಾಸ. ಇದು ಭಗಿನಿ. ತತ್ಸನ್ನಿಯೋಗೇನ
अनयोः एतत् एतत् तत्त्वं निपात्यते. ಇದಾನಿಂ ಈ ಪದನ ಅರ್ಥ ಮಾಡ್ಕೋಬೇಕು. ಇದೇನಂದ್ರೆ ಏತ್ ಪ್ಲಸ್ ಅಂತತ್ವಂ. ಅಂತತ್ವಂ. ಅಂತತ್ವಂ ನಾಮ ಎಂಡಿಂಗ್ ಅಲ್ಲಿ ಅಂತ. ಏತ್ ಪ್ಲಸ್ ಅಂತತ್ವಂ ಜಸ್ತ್ವ ಸಂಧಿನಿಂದ ಏದಂತತ್ವಂ ಅಂತ ಬರುತ್ತೆ. ಅಂತ ಇತ್ಯುಕ್ತೆ ಎಂಡಿಂಗ್ अपि भवति, अंत अपि अंतर्गतः अपि भवति खलु. अत्र एंडिंग इत्येव अर्थः अस्माभिः स्वीकर्तव्यः. कस्य एंडिंग अस्माकं तद् उदाहरणं दृष्ट्वा व्याख्यानं दृष्ट्वा एव अस्माभिः तद् ज्ञायते. एकनिमिषं द्वारे केनापि आगतम्. अहं द्वारम् उद्घाट्य आगच्छामि. क्षणमेकम्. कविता भगिनी वदतु भगिनी. निपात्यते इत्युक्ते निपात्यते तत्सन्नियोगेन अनयोः निपात्यते. अहं न लिखितवती. नपुंसकलिङ्गमेव निपात्यते वा. नी उपसर्गपूर्वक वा पात्यते. प्रायः उपसर्गः. पुस्तके दत्तं वृत्तिः अस्ति किल भगिनी. तद् कण्ठस्थीकरणार्थं बहु क्लिष्टम् अस्ति. बहु. अहं प्रयत्नम् स्वीयेन वाक्येन एव लेखनीयम्. प्रयत्नमपि न कृतवती कण्ठस्थी. इदानीं सः दर्शितवान् किल. साक्षात् काशिका पुस्तके अस्ति तदेव दत्तवन्तः अत्रापि. बहु समयं. काव्यपाठस्य प्रथम एतदासीत् किल फस्ट् पार्ट्. तत्र लघुसिद्धान्तकौमुद्याः आसीत्. लीलावती भगिन्या उक्तम्. प्रथमपाठः न, फस्ट् पेपर् आसीत् किल. तर्हि अत्र एदन्तत्वं नाम तत्र एत् नाम किम्? प्रत्याहारः. प्रत्याहारः न. इदानीम् आत् गुणः इति अस्ति किल. गुणः नाम आकारः. एत् नाम एकारः इत्येव. एकारः निपात्यते. निपतति इति पदं श्रुतं वा? पतति. निपतति नाम नीचैः पतति इति. नीचैः पतति इति वा? इत्युक्ते ಅಲ್ಲಿ ಬೀಳುತ್ತೆ. ಈ ಏಕಾರ ಅಲ್ಲಿ ಹೋಗಿ ಕುತ್ಕೊಳ್ಳುತ್ತೆ ಅಂತ. ಅದಕ್ಕೆ ನಿಪತತಿ ನಿಪಾತ್ಯತೆ. ಇದಾನಿಂ ಉದಾಹರಣಾನಿ ಪಠತು ಭगिनी. पारे गंगं पारं गंगायाः. अत्र पश्यतु. समस्तपदे एकारः अस्ति वा? एदन्तत्वं भवति इति. पारगंगम् इति नास्ति. समस्तपदे पारे गंगम् इति अस्ति. पारे यमुनं पारं यमुनायाः. सर्वेपि समानमेव. मध्ये गंगं मध्यं गंगायाः इत्यादि. तर्हि अत्र सर्वदा षष्ठी एव भवेत् इति षष्ट्यन्तेन एव समस्यते इत्यपि उक्तम्. पुनश्च अत्र पदद्वयमस्ति. पारमध्ये इति सूत्र, क्षम्यतां, पारमध्ये इति सूत्रे लिखितम् अस्ति. पारमध्ये षष्ट्या वा इति. इदानीं वा इत्यस्य कः अर्थः? वा इत्यस्य अर्थः अस्ति, यदि वयं पारे गङ्गम् इति
लेखितुं न इच्छामः तर्हि एवमपि लेखितुं शक्नुमः। गंगापारम, गंगापारम इत्यस्य किं भवति विग्रहवाक्यं? गंगायाः पारं। तदेव, गंगायाः पारं नाम एतद् विकल्पेन एवं, यदि समासः न क्रियते चेत् गंगापारं गंगायाः पारं षष्ठी तत्पुरुषः समासः। यदि समासः क्रियते चेत् पारे गंगम अव्ययीभाव समासः। यमुना पारं, यमुनायाः पारं, गंगा मध्यम, गंगायाः मध्यम। अत्र वा इति अस्ति इत्यस्य अर्थः इट इज ऑप्शनल। नित्य समासः न, नित्य समासः न, अतः गंगापारं यमुनापारम् इत्यपि वयं लेखितुं शक्नुमः। स्पष्टं वा? महोदय। अस्तु, अन्तिमम् एतत्, तदनन्तरम् अभ्यासः। किमर्थं कर्सर्? इदानीं रूपा भगिनी, सर 5 मिनिट्स्। सूत्रम् अन्यपदार्थे च संज्ञायाम्। इत्र किम् अस्ति? अन्यपदार्थे, यथा बहुव्रीहौ अन्यपदार्थः, भवन्तः स्मरन्ति वा? दृष्टसागरः, दृष्टसागरः कः? हनुमान् अथवा अन्यः कश्चन, अथवा स्वामी विवेकानन्दः। सः कन्याकुमारी तीरे स्थित्वा समुद्रं पश्यति, सः अपि दृष्टसागरः। अत्र केवलं हनुमान् इति चिन्तयतु। सरि, अन्यपदार्थे कंडीशन् द्वयम् अस्ति। संज्ञायां, केवलम् अन्यपदार्थेन संज्ञायाम् अपि भवेत्। संज्ञा शब्दः नाम टेक्निकल टर्म, सम नेम, नेम, संज्ञा नाम नेम। इदानीं वृत्तिं पठतु भगिनि। वृत्तिः नदीभिः सह सुबन्तमन्यपदार्थे वर्तमानं संज्ञायां गम्यायां नित्यं समस्यते अव्ययीभावश्च समासो भवति। भागः सर्वेषु वाक्येषु वर्तते, सर्वासु वृत्तिषु वर्तते। एषः अव्ययीभावः समासः इति। तर्हि अत्र केचन कंडीशन्स् सन्ति। नदीभिः सह, तर्हि नदीवाचकं पदं भवेतेव एतत्। नदीभिः सह सुबन्तम्, अन्यपदार्थे वर्तमानं सुबन्तं। तर्हि नदीभिः सह अन्यपदार्थ, अत्र अव्ययम् एव नास्ति, सर्वत्र अव्ययं सुबन्तेन सह आसीत्। अत्र नदीभिः सह अन्यत् सुबन्तं भवेत्। तर्हि डैश प्लस डैश इज इक्वल टू डैश, अव्ययं प्लस सुबन्तं इज इक्वल टू समासः इति पूर्वम् अस्माभिः लिखितम्। अत्र नदी शब्दः भवेत् प्लस सम सुबन्तं प्लस तं सुबन्तं is equal to samasa. But this subantam should be what type? Anyapadaarte vartamanam bhavet. This subantam should be helping us to refer to anyapadartha. Anyapadartha, and it should be sangnyapadam. And it should be sangnyapadam. Two conditions, A, B. Tadeva sutre api likitam asti. Anyapadaarte cha sangnayam. Ide ayameva mukhyanshah. संज्ञायां, then नित्य समासः, नित्यं समस्यते। इदानीं उदाहरणं पठतु भगिनि। उत्तमगङ्गम् आवरणे अस्ति देशः। उन्मत्तगङ्गम् देशः। उन्मत्ता गङ्गा यत्र सः। इदानीं अस्य अर्थः कः इत्युक्ते, यथा डेल्ली इति स्थानस्य, देशस्य नाम, बेंगलूर इति देशस्य नाम, तद्वदेव कस्यचन देशस्य नाम अस्ति उन्मत्तगङ्गम् इति। देशस्य नाम अस्ति, संज्ञापदम् अस्ति उन्मत्तगङ्गम्।
इदानीं बेङ्गलूरु इति नाम कथं प्राप्तं? केचन वदन्ति बेन्दकाळूरु इति। तद्वदेव कश्चन देशः उन्मत्तगङ्गम् इति नाम कथं प्राप्नोत् इत्युक्ते तत्र गङ्गा उन्मत्ता भवति इत्युक्ते तस्य वेगः, तस्य प्रवाहः अत्यधिकः भवति। अतः गच्छता कालेन तस्य देशस्य नामकरणमेव उन्मत्तगङ्गम् इति जातम्। अत्र नदीभिः सह नदीवाचकं पदमस्ति, सुबन्तम् अस्ति, उन्मत्त इति। पुनश्च एतत् सुबन्तं संज्ञायाम् अस्ति, कस्यचन देशस्य साक्षात् नाम अस्माकं किं मैप् मध्ये दृश्येत। It has to be a name of a place. ಮಹೋದಯ, ಈಗ ಇರೋ ಯಾವ್ದಾದ್ರು ದೇಶದಕ್ಕೆ ನೀವು ಉದಾಹರಣೆ ಕೊಡಕ್ಕಾಗತ್ತಾ? ಗೊತ್ತಿಲ್ಲ, ಅದು ನಾವು ನೋಡ್ಬೇಕು. ಯಾಕಂದ್ರೆ ಆಗಿನ ಕಾಲದಲ್ಲಿ ಆ ರೀತಿ ಹೆಸರುಗಳು ಇಟ್ಕೊಂಡಿದ್ರು. ಯಾಕಂದ್ರೆ ನದಿ ಎಲ್ಲಿರುತ್ತೋ ಅಲ್ಲೇ ಅಲ್ವಾ ಜನರು ವಾಸೆ ಮಾಡೋದು. ಯಾಕಂದ್ರೆ ನೀರ್ ಬೇಕು. ಸೊ ಆ ನದಿ ಪ್ರವಾಹ ನೋಡ್ಕೊಂಡು ಅದಕ್ಕೊಂದು ಸ್ಥಾನಕ್ಕೊಂದು ಹೆಸರು ಕೊಟ್ಬಿಟ್ರು, ಲೋಹಿತ ಗಂಗಂ. ಅಂದ್ರೆ ಈ ಜಾಗದಲ್ಲಿ ಗಂಗದ್ದು ವರ್ಣ ಲೋಹಿತ ವರ್ಣ, ಅಂದ್ರೆ ರೆಡ್ ಅಲ್ವಾ? ರೆಡ್ ಸ್ವಲ್ಪ ಕೆಂಪ ಕಾಣಿಸ್ತಂತೆ ಅಲ್ಲಿ ಆ ಗಂಗಾ. ಸೊ ಆ ದೇಶಕ್ಕೆ ಹೆಸರು ಹಂಗೆ ಕೊಟ್ಬಿಟ್ರು, ಅದು ಲೋಹಿತ ಗಂಗಂ ಗಚ್ಚಾಮಿ. ಸೆಟಲ್ಮೆಂಟ್ ಆಗಿರುತ್ತೆ. ಉನ್ಮತ್ತ ಗಂಗಂ ಅಲ್ಲೊಂದು ಸೆಟಲ್ಮೆಂಟ್ ಆಗಿರುತ್ತೆ. ಯಾಕಂದ್ರೆ ನದಿ ಈಗ ನಮ್ಗೆ ಕಾವೇರಿ ಪೈಪ್ ಲೈನ್ ಇದೆ, ನಾವು ಬೇಕಾದ್ರೂ ಮರುಭೂಮಿಯಲ್ಲಿ ಹೋಗಿದ್ರು ನಮ್ ಕಾವೇರಿ ನೀರು ಸಿಗುತ್ತೆ. ಸೊ ಆ ದಿನ ಕಾಲದಲ್ಲಿ ನದಿ ಎಲ್ಲಿದ್ಯೋ ಅಲ್ಲೇ ವಾಸೆ ಮಾಡ್ಬೇಕು, ಅಲ್ಲೇ ಅವರು ಜೀವನ ಮಾಡ್ಕೋಬೇಕು. ಸೊ ಆ ನದಿದು ಪ್ರವಾಹ ಯಾವ ರೀತಿ, ಎಲ್ಲರೂ ನಾನು ಗಂಗಾ ತೀರೆಯಲ್ಲಿದ್ದೀನಿ ಅಂದ್ರೆ ಎಷ್ಟು ಉದ್ದ ಗಂಗಾ. ಸೊ ಅದಕ್ಕೋಸ್ಕರ ಇಲ್ಲ ನಾನು ಉನ್ಮತ್ತ ಗಂಗದಲ್ಲಿದ್ದೀನಿ, ಇಲ್ಲ ನಾನು ಲೋಹಿತ ಗಂಗದಲ್ಲಿದ್ದೀನಿ, ಇಲ್ಲ ನಾನು ಶ್ವೇತ ಗಂಗದಲ್ಲಿದ್ದೀನಿ. ಓಹ್, ಅರ್ಥ ಆಯ್ತು ನೀನ್ ಎಲ್ಲಿದ್ದೀಯಪ್ಪ ಅಂತ. ಹಂಗೆ महोदय, परन्तु अत्र अव्ययमेव नास्ति किल? अव्ययम् एव नास्ति, तदेव किल अव्ययी भावः नाम किं? यद् अव्ययं पूर्वम् अव्ययं नासीत्, किन्तु इदानीम् अव्ययम् अभवत्। अन्येषु उदाहरणेषु एकं वा अव्ययम् आसीत्, किन्तु नियमः नास्ति। एकं वा अव्ययम् आसीत्, किन्तु नियमतया एकम् अव्ययं भवेत् एव इति नियमः नास्ति। अव्ययं नास्ति चेदपि अत्र अव्ययं भविष्यति, अतः अव्ययी भवति, अव्ययी भावः। महोदय, एतावन्तीनि एव वा अव्ययी भावश्च? वस्तुतः बहूनि सन्ति, अनेकानि सन्ति। अस्माकं पाठ्यक्रमे मुख्यतया एतानि सूत्राणि दत्तानि सन्ति। यदि अस्माकं जिज्ञासा अस्ति चेत् वयं लघुसिद्धान्तकौमुदी अथवा साक्षात् अष्टाध्यायीं पठितुं शक्नुमः। नो चेत् अष्टाध्यायी प्रवेशग्रन्थः इति मया परिचयितं, तस्मिन् ग्रन्थे इतोपि कानिचन सूत्राणि सन्ति, तिलकवर्यस्य ग्रन्थे। किन्तु अस्माकं पाठ्यक्रमे एतावन्ति एव सूत्राणि सन्ति। तर्हि वयं किं कुर्मः? अद्य कश्चन अतिथिः आगतः, अतः अभ्यासं स्वयं कुर्मः। यत्र अस्माकं संशयः अस्ति चेत् तत् अस्माकं गणे वयं चर्चां करिष्यामः। किन्तु यतोहि अस्माभिः अत्र विषयाः सम्यक् अवगताः अधुना, अव्ययी भावः नाम कः इति। तत्र कानिचन एव सूत्राणि सन्ति, स्वयं वयम् अभ्यासं कुर्मः। तर्हि श्वः तत्पुरुषसमासस्य चर्चा भविष्यति। तर्हि अहम् अत्र स्थगयामि। अस्तु महोदय, धन्यवादः महोदय। अस्तु, अहं शान्तिमन्त्रम् उक्त्वा पाठं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे प्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, धन्यवादाः मित्राणि। धन्यवादः।